कण्ठशोभित कौस्तुभ पद्मनाभः वेदगर्वः चन्द्रसूर्यः विलोचनः जगन्नाथ लोकनाथ नीलाद्रिः सह परोहरि दीनबन्धुर्दया सिन्धु कृपालुः च नरक्षकः अम्बुपाणि चक्रपाणि पद्मनाभो नरतमः जगत्तांग पालकव्यापी सर्वव्यापी सुरेश्वरः लोकराजो देवराजो चक्रभूपश भूपतिः नीलाद्रि बद्रीनाथश्च अनन्तः पुरुषोत्तमः ध्यायः कल्पतरुः विमला प्रीतिवर्धनः बलभद्र वासुदेवः माधव मधुसूदनः दैत्यारिः कुण्डरीकाक्षो वनमालिः बलप्रियः ब्रह्मा विष्णु तुष्मी वंशो मुरारिः कृष्णकेशवः श्रीराम सच्चिदानन्द गोविन्दः परमेश्वरः विष्णुर्विष्णुर्महाविष्णुर्प्रभः विष्णुर्महेश्वरः लोककर्ता जगन्नाथो महीकर्ता महाजतः महर्षिः कपिलाचार्यो लोकाचार्यः सुरहरिः वात्मचाजी बापाडश्च शूरसंसारपारका एकोमेको मम प्रियो ब्रह्मवादी महेश्वरः द्विभुजश्च चतुर्बाहु शतबाहु सहस्रः पद्मपत्र विशालाख्य पद्मगर्भ परहरि पद्महस्तः देवपालो दैतरी दैत्यनाशः चतुर्मूर्ति चतुर्बाहु चतुर्नानन सेविता पद्महस्तः चक्रपाणि शंखहस्त गदाधरः महावैकुण्ठवासी च लक्ष्मीप्रीतिकर सदा।